नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। आपको अपने व्यक्तिगत डीएनए को समझना होगा। चीजें इसलिए न करें क्योंकि मैंने नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। सच्चे रहना होगा। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे। नमः शंभवाय चे महोभवाय चे नमः शंकराय चे मस्कराय चे नमः शिवपतराय चे।
नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च
नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च नमः शम्भवाय च महोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवपतराय च
नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव च शिवपतराय च
नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिव शिवपतराय च
नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च नमः शंभवाय च महोभवाय च नमः शंकराय च मस्कराय च नमः शिवपतराय च
नमः शंभवाय चे मवो भवाय चे नमः शंकराय चे मस्कराय चे नमः शिवचे शिवपतराय चे नमः शंभवाय चे मवो भवाय चे नमः शंकराय चे मस्कराय चे नमः शिवचे शिवपतराय चे नमः शंभवाय चे मवो भवाय चे नमः शंकराय चे मस्कराय चे नमः शिवचे शिवपतराय चे नमः शंभवाय चे मवो भवाय चे नमः शंकराय चे मस्कराय चे नमः शिवचे शिवपतराय चे नमः शंभवाय चे मवो भवाय चे नमः शंकराय चे मस्कराय चे नमः शिवचे शिवपतराय चे नमः शंभवाय चे मवो भवाय चे नमः शंकराय चे मस्कराय चे नमः शिवचे शिवपतराय चे